Namaskar. Today, Srimad Valmiki Ramayana, in that Sundarakanda Parayana, that 13th Sarga, now saying about Anjaneya's other name, Maruti. Maruti felt very bad and having tiredness. He is fed up and having tiredness. He is searching everywhere. But Anjaneya, Maruti has not seen Sita Devi. So Maruti felt very sad and having tiredness. The total slohams in this particular chapter is about around more than 60. 73 chapters, 73 slohams are there. In this, now the chanting of this Sundarakandam, all be pray God Hanumanji, and by inner side you say Sri Rama Jai Rama Jai Jai Rama. This one, and you hear it, all your sorrows, worries, your health problems, all will be removed. Vimanattu susankramya prakaram hariyudavaha Hanuman vegavana siddhyata vidyudganantare samparighramya Hanuman ravanasya nivechanat adrishtva janakim sitam apravitvasanam kavihi puyishtham lolita lanka ramasya sarada priyam nahi pashyami vaidehim Sitam sarvanga sobanam Palvalani tadakani saramsi saridastataha Nadyo anupavanandacha durgacha dharanidaraha Lolita vasuta sharva nadupashyami janaki Iha shampadina Sita ravanasya nivechane Agyata gridrajanena cha bashyami damaham Kim nu Sitada Vaidehi Maithili Janagatmaja Upateshthita Vivacha Ravanam Tushtasarinam Shipramudbhatato manye Sita Mataya Rakshasah Pipyato Ramapana Mantra Padita Bhavet Adava Hriyamanaya Padisynta Nishevite Manye Patitamaryaya Hritam Preshya Sagharam Ravanashyoruvokena Bujabhyam Pididena Cha Daya Manye Visalakshya Jagdam Jivitamayaya Ubaryubarivanunam Shakaram Kritamastataha Viveshtamana Patita Samutre Janagatmaja Aho Shutrena Shanena Rakshandi Silamatmanah Abandhur Bhakshita Sita Ravanena Tabashvini Atava Rakshasendrasya Patni Pasidekshana Atushta Tushtabhavabir Bhakshita Sapavishyati Sampurna Chandra Pradimam Batmapatra Nishveshanam Ramasya Dhyayati Vagdram Panjadvam Kripana Gadaha Ha Rama Lakshmane Dhyayam Ho Yadye Sheti Maithili Vilabhya Bahuvaidehi Niyastadeha Bhavishyati Adava Nihita Manye Ravanasya Nivechane Nunam Valapyate Sita Bajjaraste Vasharika
जनगस्य सीता सीता रामपत्नी सुमध्यमा गदमुद्बलभद्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रनष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदितं शमं निवेद्यमानदोष स्याद्दोषः स्यादनिवेदने गतं नो खलु गर्धव्यं विषमं प्रतिपाति मे असमिन्नेवं गते कार्ये प्राप्तकालं शमं च किं भवेन्निति मतं भूयो हनुमान् प्रव्यशारयन् यतिश्सीतामन् दृष्टवाहं वानरेन्द्रपुरीमितः कमिष्यादि ददः को मे पुरुषोर्धो भविष्यति ममेतं लङ्कनं व्यर्थं सागरस्य भविष्यति प्रवेच्चैव लङ्काय राक्षसानां च दर्शनं किं मां पश्यति सुग्रीवो हरयो वा समागताः किष्किन्धां समनुप्राप्तौ धौवा दशरात्मजौ गद्वादु यदुकागुंस्तं वश्यामि परमप्रियं न तिष्ठेति मया सीता ततश्चद्यक्षति जीवितं परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियादिविधानं सीतानिमित्तं दुर्भाग्यं श्रुत्वा स न भविष्यति तं तु कृष्णकतं दृष्ट्वा पञ्चत्वगदमानसं पृचानुरुग्धो मेधाविन भविष्यति लक्ष्मणः विनष्टौ प्रादरौ सिद्ध्वा परतो अभिमर्ष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो अपि न भविष्यति पुत्रान् मृतान् समिष्यादन भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च संशयः कृतज्ञः सत्यसुन्दश्च सुग्रीवः प्लवकादिवः रामं तथागतं दृष्ट्वा ददश्रद्यष्यति जीवितं दुर्मा व्यदिते नीना निरानन्दा तपस्विनी पीडिता भर्दृकेण रुमा रुष्यन्ति जीवितं वालिजेन तुकेन पीडिता शोकगर्षिताः पञ्चद्वं च कते राज्ञी तारापि न भविष्यति मादो पित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारो अभ्यङ्गद कस्मात् धारयिष्यति जीवितं भर्तृजेन तुचोकेन ह्यभिभूता वनौकशः शिरांस्यपि हनिष्यन्ति दलैर्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना लालिताः कविराजेन प्राणां शक्ष्यन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेध्य कविकुञ्जराः सपुत्रदाराः सामाध्या परिद्रव्यक्षणपीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेध्य विषमेषु च विषमुद्भन्तनं वापि प्रवेचं ज्वलनस्य च वा उपवाचमतो शस्त्रं प्रसरिष्यन्ति वानरः कोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशच्च नाशच्चैव वनौकसां सोऽहं नैव कमिष्यामि किष्किन्धां नगरीमितः न हि संयक्ष्यां दृष्टुं सुग्रीवं मैथिलीं विना मम यकच्छति शेषस्ते धर्मात्रोणो महारथौ आचयादौ दृश्यते वानरा च मनस्विनः हस्तादानो मुखादोनो नियता वृषमूलिका वानप्रस्थोपविश्यामि यदृष्ट्वा जनकात्मजं साकरानुभजे देजे बहुमूलबलोदके सीतां कृत्वा प्रविश्येमि समित्रमरणीसुतम् उपविष्टस्य वा सम्यग् लिङ्गिनं साधयिष्यदः
शरीरं भक्षयिष्यन्ति वायसाः श्लापदानि च इतं महर्षिभिर्दृष्टं निर्याणमिति मे मतिः सम्यकाबह प्रविश्येमि न शेत्पश्यामि जानकीं सूज्यातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना शिररात्राय मम सीतामपश्यदः तावसो वापविष्यामि नियतो वृक्षमूलिकः नेदः प्रतिगमिष्यामि दामदृष्ट्वासि देशनाम् यदीदः प्रतिगच्छामि सीतामनधिगम्यता अङ्गदः सहदैः सर्वैर्वानरैर्न भविष्यति विनाचे बहवो दोषा जीवन् प्राप्नोति भद्रकं तस्मात् प्राणान् दरिष्यामि ध्रुवो जीवति सङ्गमः एवं बहुविधं दुःखं मनसा धारयन् मुहुः नात्यगच्छत् तदा पारं शोकस्य कविकुञ्जरः ततो विक्रममासत्य धैर्यवान् कविकुञ्जरः रावणं वा वदिष्यामि दशग्रीवं महाबलं रामपत्नी हृतायेन प्रत्याशीर्णं भविष्यति अदवैनं समुत्क्षिप्य उपर्युपरिशाकरो रामायो बहरिष्यामि पशुं वसुपदेरिवः इति चिन्तां समापन्न सीता मनधिगम्यता ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं दावतेदां पुरीं लङ्कां विशिनोमि पुनः पुनः सम्पादिवसनाच्चापि रामं यद्यातयाम्यहम् अपश्यन् राघवो भार्यं निर्दहेत् सर्ववानरन् इहैव नियदाहोरो वत्स्यामि नियतेन्द्रियः न मद्गृते विनश्येयुः सर्वे ते नरवानरः अशोकवनिगाशेयं दृश्यते या महात्रुमा इमा खचितमिष्यामि न हीयं विचिता मया वसुन् रुद्रांसु तथा नित्या नश्विनौ मरुतो अभिचः नमस्कृत्वा कमिष्यामि रक्षसां शोकवर्धनः जित्वा धूराक्षसान् सर्वानिष्वागुगुलनन्दिने सम्प्रदयास्यामि रामययता सिद्धिं तपस्विने समुहृदमिव ध्यात्वा चिन्तावक्रदितेन्द्रियः उदतिष्ठन् महातेज हनुमान् मारुतात्मजः नमोऽस्तु रामाय स लक्ष्मणाय देवै च दस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमोनिलाभ्यै नमोऽस्तु चन्द्रार्घमरुद्गणेभ्यः इमामधिगच्छामि न हीयं विचिता मया श्रद्धेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुति दिशः सर्वा समाओघ्य ह्योवो घवणिकां प्रति सकत्वा मनसा पूर्वमचकावणिकां शुभाम् उद्धरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुला भविष्यति वनाकुलः अशोकवनिका चिन्त्या सर्वसंस्कारसंस्कृता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवान् अभिशर्वात्मा नादिशोभं प्रवादिवैः संसिब्धो अयं मयात्मा च रामार्ते रावणस्य च सिद्धिं मे संविदायस्तन्ति देवासर्षिगणास्त्यवः ब्रह्मा स्वयंभूर्भगवान् देवाच्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरुहुतश्च वज्रभृत् वरुणः पाशहस्तज्झ सोमा दिव्यौ ददैव च अव्विनौ च महात्मानौ मरुदः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां सैव यः प्रभुः दास्यन्ति मम ये चान्ये
ह्यत्रिष्ठामधिगोचराः तदुन्नसं पाण्डुरन्थमवृणं सुशीर्मितं भस्मबलाचलोचनं त्रश्ये ततार्यवदनं गतान्यहं प्रसन्नधारादिवधुव्यदर्शनं शूद्रेण पापेन नृचं च कर्मणाः सुतारुणालङ्कृतः वेषधारिणाः बलाभिभूता ह्यबलादवश्विनी गतं नु मे तुष्टिपदे अद्य सा भवेत् इति श्रीमद्रामायणे सुन्दरकाण्डे त्रयोदशः सर्गः श्रीराम जय जय राम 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 जय बोल आंजनेय स्वामी की जय. This discourse by S. Janardhanan, Chennai. Thank you.